सर्वजनं मे वसमानय स्वाहा ओम द्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदा सर्वजनं मे वसमानय स्वाहा ओम द्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदा सर्वजनं मे वसमानय स्वाहा ओम द्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदा सर्वजनं मे वसमानय स्वाहा ओम द्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदा सर्वजनं मे वसमानय स्वाहा ओम द्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदा सर्वजनं मे वसमानय स्वाहा ओम हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः ओम राजाधिराजाय प्रसह्य साहिने नमामयं वै श्रवणाय कुर्महे समे कामान् कामकामानि भक्त्यं कामेश्वर वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओम ऐं कैयैरहरीं क्लीं आसाकालनीं सौः साकालहरीं श्रीं विष्णुं विष्णुवषट्कारो भूतभव्यभवत्प्रभुः बोधगुर्बोध उद्भावो बोधात्मा बोधभावनः ओम हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः ओम राजाधिराजाय रसैः साहिने नमामयं वै श्रवणाय कुर्महे समे कामान् कामकामानि भक्त्यं कामेश्वर वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओम ऐं कैयैरहरीं क्लीं आसाकालनीं सौः साकालाहरीं श्रीं आत्मा परमात्मा च मुक्तानां परमान्ते अव्ययः पुरुषसाक्षी क्षेत्रज्ञोक्षरेव च ओम हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः ओम राजाधिराजाय परसह्य साहिने नमामयं वै श्रवणाय कुर्महे समे कामान् कामकामानि भक्त्यं कामेश्वर वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओम ऐं कैयैरहरीं क्लीं आसाकरणीं सकलाह्रीं श्रीं योगो योगविदाम्यता प्रधान पुरुषेश्वरः नारसिंहो श्रीमान् केशवः पुराण पुरुषोत्तमः ओम हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः ओम राजाधिराजाय रसैः साहिने नमामयं वै श्रवणाय कुर्महे समे कामान् कामकामानि भक्त्यं कामेश्वर वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओम ऐं कैयैरहरीं क्लीं आसाकरणीं सौः साकालनीं श्रीं सर्वस्ताणुः भूतादिन्द्रियः सम्भवो भवनभक्ता प्रभो प्रभुरीश्वरः ओम हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः ओम ऐं कैयैरहरीं क्लीं आसाकरणीं सौः साकालनीं श्रीं स्वयंभू सुम्रादित्यः पुष्कराक्षो महात्मनः अनादिरद्रोदता विधाता धातुरुत्तमः ओम हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः ओम ऐराजाधिराजाय प्रसह्य साहिने नमामयं वै श्रवणाय कुर्महे समे कामान् कामकामानि भक्त्यं कामेश्वर वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओम ऐं कैयैरहरीं क्लीं आसाकरणीं सौः साकालाह्रीं श्रीं अप्रभयोर्षेकेशः भक्तरामो अमरप्रभुः विश्वकर्मामनुस्तस्ता सविस्तस्तरोत्तमः ओम हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः ओम राजाधिराजाय रसैः साहिने नमामयं वै श्रवणाय कुर्महे समे कामान् कामकामानि भक्त्यं कामेश्वर वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओम ऐं कैयैरहरीं क्लीं आसाकरणीं सौः साकालाह्रीं श्रीं अग्राख्यशास्त्रविष्णो लोहिताक्षप्रदर्शनः प्रभूत श्रीगुरुत्वमा पवित्रं मङ्गलं परं ओम हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः ओम राजाधिराजाय प्रसह्य साहिने नमामयं वै श्रवणाय कुर्महे समे कामान् कामकामानि भक्त्यं कामेश्वर वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओम ऐं कैयैरहरीं क्लीं आसाकरणीं सौः साकालाह्रीं श्रीं ईशानः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मुक्तूरः ओम हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः ओम राजाधिराजाय प्रसह्य साहिने नमामयं वै श्रवणाय कुर्महे समे कामान् कामकामानि भक्त्यं कामेश्वर वै श्रवणो ददातु कुबेराय वै श्रवणाय
महाराजाय नमः ओम ऐं कैलह्रीं क्लीं सकलनीं सौः सकलह्रीं श्रीं ईश्वरो विक्रमोदर्मे वेदा विक्रमक्रमः अनुत्तमोदरादर्शः कृतज्ञकृतरात्मवाण्ड ओम हिरण्यवर्णां हरिणीं समन्नरजितश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः ओम राजाधिराजाय प्रसह्य साहिने नमो वयं मये श्रवणाय कुर्महे समे कामान् कामानि भक्तं कामेश्वर वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओम ऐं कैलह्रीं क्लीं सकलनीं सौः सकलह्रीं श्रीं सुरेशस्मरणं सन्मा विश्वरिता प्रजापवः समस्तरो व्यलः प्रैच्ये सर्वदर्शनः ओम हिरण्यवर्णां हरिणीं समन्नरजितश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः ओम राजाधिराजाय प्रसह्य साहिने नमः वयं मये श्रवणाय कुर्महे समे कामान् कामानि भक्तं कामेश्वर वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओम ऐं कैलह्रीं क्लीं सकलनीं सौः सकलनीं त्रिमज सर्वेश्वर सिद्धि सर्वादिच्युतः वृषाकप्रभिहत्मा सर्वयोगविनिस्मृतः ओम हिरण्यवर्णां हरिणीं समन्नरजितश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः ओम राजाधिराजाय प्रसह्य साहिने नमः वयं वै श्रवणाय कुर्महे समे कामान् कामानि भक्तं कामेश्वर वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओम त्रीं ह्रीं क्लीं वसुर्वसुमनासत्य समात्मा समितसमः अमोघमण्डलिकाक्षो वृषकर्मा वृषाकृतिः ओम हिरण्यवर्णां हरिणीं समन्नरजितश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः ओम राजाधिराजाय प्रसह्य साहिने नमः वयं वै श्रवणाय कुर्महे समे कामान् कामानि भक्तं कामेश्वर वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओम ऐं कैलह्रीं क्लीं सकलनीं सौः सकलह्रीं श्रीं रुद्रो बहुसरा बभ्रुः पेष्वयोनि शुचिस्रवाः अमृतशाश्वतस्थाणुः परारुः महातपाः ओम हिरण्यवर्णां हरिणीं समन्नरजितश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः ओम राजाधिराजाय प्रसह्य साहिने नमः वयं वै श्रवणाय कुर्महे समे कामान् कामानि भक्तं कामेश्वर वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओम त्रीं ह्रीं क्लीं सर्वकर्तृद्भानुः विश्वक्षेनो जनार्दनः वेदो वेदवदव्यङ्गो वेदाङ्गो वेदविद्कविः ओम हिरण्यवर्णां हरिणीं सुवर्णरजितश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः ओम राजाधिराजाय प्रसह्य साहिने नमः वयं वै श्रवणाय कुर्महे समे कामान् कामानि भक्तं कामेश्वर वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओम ऐं कैलह्रीं क्लीं सकलनीं सौः सकलनीं श्रीं लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूह चतुर्दंष्ट्र चतुर्भुजः ओम हिरण्यवर्णां हरिणीं समन्नरजितश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः ओम राजाधिराजाय प्रसह्य साहिने नमः वयं वै श्रवणाय कुर्महे समे कामान् कामानि भक्तं कामेश्वर वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओम ऐं कैलह्रीं क्लीं सकलनीं सौः सकलह्रीं श्रीं ब्राजिष्णुर्बोधमुक्ता सहितजितादिजः अनुभोविजोजता विश्वयोनिः पुरभस्वः ओम हिरण्यवर्णां हरिणीं समन्नरजितश्रियां चन्द्रां हिरण्मयीं ओम राजाधिराजाय ओम त्रीं ह्रीं ओम लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षप्रतापतः चतुरात्मा चतुर्व्यूह चतुर्दंष्ट्र चतुर्भुजः ओम हिरण्यवर्णां हरिणीं समन्नरजितश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः ओम राजाधिराजाय प्रसह्य साहिने नमः वयं वै श्रवणाय कुर्महे समे कामान् कामानि भक्तं कामेश्वर वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओम हिरण्यवर्णां हरिणीं समन्नरजितश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः ओम राजाधिराजाय प्रसह्य साहिने नमः वयं वै श्रवणाय कुर्महे समे कामान् कामानि भक्तं कामेश्वर वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओम हिरण्यवर्णां हरिणीं
जातवेदो ममावह ओम राजाधिराजाय प्रसह्य साहिने नमः वैमहि श्रवणाय प्रमहे मुसले कामाय मृत्युं कामहे सुरवै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओम त्रिं ह्रीं क्लीं ओम त्रिं ह्रीं क्लीं ओम हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ओम राजाधिराजाय प्रसह्य साहिने नमः वयं वै श्रवणाय ब्रह्मे समे कामानि भक्तिं कामहे सुरवै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओम त्रिं ह्रीं क्लीं भ्राजिष्ठिर्भोजनमुक्ता सहिष्ठुजगदादिजः अनगोविजयोजता यस्योनिपुनर्वसुः ओम ओम हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ओम राजाधिराजाय प्रसह्य साहिने नमः वयं वै श्रवणाय ब्रह्मे समे कामानि भक्तिं कामहे सुरवै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओम त्रिं ह्रीं उपेन्द्रो महाराजं सुरोधुरः चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ओम त्रिं ह्रीं क्लीं